मातङ्गी महाविद्या कवचम्। श्रीदेव्युवाच। साधु साधु महादेव कथयस्व सुरेश्वरः। मातङ्गी कवचं दिव्यं सर्वसिद्धिकरं नृणाम्। श्री ईश्वर उवाच। शृणु देवि प्रवक्ष्यामि मातङ्गी कवचं शुभं। गोपनीयं महादेवि मौनी जापं समाचरेत्। मौनी जापम समाचरेत मतलब पाठ उच्च स्वर में नहीं करना है, इसका पाठ जो है मौन स्वर में किया जाए। विनियोगः। ओम अस्य श्री मातंगी कवचस्य श्री दक्षिणामूर्ति ऋषिः विराट छंदो मातंगी देवता चतुर्वर्ग सिद्धये पाठे विनियोगः। कवचम्। ॐ शिरो मातंगिनी पातु भुवनेशी च चक्षुषी तोडला कर्णयुगलं त्रिपुरावदनं मम। पातु कण्ठे महामाया हृदि माहेश्वरी तथा त्रिपुष्पा पार्श्वयोः पातु गुदे कामेश्वरी मम। ऊरुद्वये तथा चण्डी जङ्घयोश्च हरप्रिया महामाया पादयुग्मे सर्वाङ्गेषु कुलेश्वरी। अङ्गं प्रत्यङ्गकं चैव सदा रक्षतु वैष्णवी। ब्रह्मरन्ध्रे सदा रक्षेन् मातङ्गी नाम संस्थिता। रक्षेन्नित्यं ललाटे च महापिशाचिनीति च नेत्रयो सुमुखी रक्षेत् देवी रक्षतु नासिकां। महापिशाचिनीं पायान् मुखे रक्षतु सर्वदा। लज्जा रक्षतु मां दन्तान् चोष्ठौ सम्मार्जनीकरा। चिबुके कण्ठदेशे च ठकारत्रितयं पुनः सविसर्गं महादेवी हृदयं पातु सर्वदा। नाभिं रक्षतु मां लोला कालिकावतु लोचने। उदरे पातु चामुण्डा लिङ्गे कात्यायनी तथा। उग्रतारा गुदे पातु पादौ रक्षतु चाम्बिका। भुजौ रक्षतु शर्वाणीं हृदयं चण्डभूषणा। जिह्वायां मातृका रक्षेत् पूर्वे रक्षतु पुष्टिका। विजया दक्षिणे पातु मेधा रक्षतु वारुणे। नैऋत्यां सुदया रक्षेत् वायव्यां पातु लक्ष्मणा। ऐशान्यां रक्षेन्मां देवी मातङ्गी शुभकारिणी। रक्षेत् सुरेशी चाग्नेये बगला पातु चोत्तरे। ऊर्ध्वं पातु महादेवी देवानां हितकारिणी। पाताले पातु मां नित्यं वशिनी विश्वरूपिणी। प्रणवं च ततो माया कामबीजं च कूर्चकं। मातङ्गिनी ज्ञेयुतास्त्रं वह्निजायावधिर्मनुः। सार्धैकादशवर्णा सा सर्वत्र पातु मां सदा। फलश्रुतिः। इति ते कथितं देवि गुह्याद् गुह्यतरं परं। त्रैलोक्यमङ्गलं नाम कवचं देवदुर्लभं। यः इदं प्रपठेन्नित्यं जायते सम्पदालयं। परमैश्वर्यमतुलं प्राप्नुयान्नात्र संशयः। गुरुमभ्यर्च्य विधिवत् कवचं प्रपठेत् यदि ऐश्वर्यं सुकवित्वं च वाक्सिद्धिं लभते ध्रुवम्। नित्यं तस्य तु मातङ्गी महिला मङ्गलं चरेत्। ब्रह्मा विष्णुश्च रुद्रश्च ये देवासुरसत्तमाः ब्रह्मराक्षसवेतालाः ग्रहाद्यां भूतजातयः। तं दृष्ट्वा साधकं देवि लज्जायुक्तं भवन्ति ते। कवचं धारयेद्यस्तु सर्वासिद्धिं लभेद् ध्रुवं। राजानोऽपि च दासत्वं षट्कर्माणि च साधयेत्। सिद्धो भवति सर्वत्र किमन्यैर्बहुभाषितैः। इदं कवचमज्ञात्वा मातङ्गीं यो भजेन्नरः। अल्पायुर्निर्धनो मूर्खो भवत्येव न संशयः। गुरौ भक्तिः सदा कार्या कवचे च दृढा मतिः। तस्मै मातङ्गिनी देवी सर्वसिद्धिं प्रयच्छति। श्रीमातङ्गी कवचं सम्पूर्णम्।